सत्यमेव जयते, सत्यमेव जयते नानृतम् सत्येन पन्था विततो देवयानः येना क्रमन्ति ऋषयो ह्याप्तकामा यत्र तत्सत्यस्य परमं विधानम्। मुंडकोपनिषत् सत्यमेव जयते इज ईक्वल टू सत्यम आत्मा मात्रमे जयिस्तुंदि। नित्यमैनदे सत्यम, नित्यं कानिदि असत्यम। ना अनृतम इज ईक्वल अनात्म एप्पुडू जयिंचदु। सत्येन देवयानः आत्मज्ञानं चेतने ऊर्ध्वलोक प्राप्ति। पंथा विततः मार्गं एर्पड़ी उन्नदि। येना अनगा देनी चेतनैते अप्तकामाः ऋषयः कोरिकलु तीरिन ऋषुलु ध्यानयोगुलु यत्र एक्कडैते सत्यस्य सत्यं आत्मतत्वं योक्क तत्परमं विधानं आ परमपदं अस्ति उन्नदो तत्र अक्कडिकि अक्रमंतिहि चेरुकुंटारु। कोरिकलन्नी तीरिन ऋषुलु ध्यान मार्गं द्वारानी सत्य निलयमैन परमपदान्नि चेरुकुंटारु, देवयानं चेस्तारु। देवयानं वेरे, पितृयानं वेरे। आत्मज्ञानं द्वारा मात्रमे सत्यलोक प्राप्ति लभिस्तुंदि అన్నది లేకపోతే లభించేది కేవలం పితృయానమే। దానివల్ల పునరపి జననమే, పునరపి మరణమే। బ్రహ్మర్షి పితామహ పత్రీజీ।